अष्टमोध्यायं प्रारंभः ध्यानम् अरुणाङ्करुणातरङ्गिताक्षीन्द्रतपासाङ्कुश पुष्पबाणचापाम् मणिमादिभिरावृताम् मयूखैः अहमित्येव विभावये भवानी। ॐ ऋषिरुवाच चण्डे च निखते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षैतेष्वसुरेश्वरः ततः कोपपराधीन चेताः कुम्भप्रतापवान् उद्योगं सर्वसैन्यानाम् दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिर्दायुधाः कम्बूनाम् चतुरशीतिः निर्यान्तस्वबलैर्वृताः कोटिवीर्याणि पञ्चाशत् असुराणाम् कुलानि वै शतङ्कुलानि धौम्राणाम् निर्गच्छन्ति ममाज्ञया कालकादौर्हृदा पौर्याः कालकेजास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञयात्तरिता मम इत्याज्ञाप्त्यासुरपतिः शम्भो भैरवशासनः निर्जगाम महासैन्यः सहस्रैर्बहुभिर्वृतः आयान्तम् चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्तनैः पूरयामासा धरणीः गगनान्तरम् ततः सिंहो महानादमतीव कृतवान् नृपा घण्टास्तनेन तन्नादमम्बिका चोपबृंहयतु धनुर्ज्या सिंहघण्टानाम् नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानन तम् निनादमुपसृत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोष्टैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुहा विष्णूनाम् तथेन्द्रश्च च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाम् ययुः यस्य देवस्य यद्रूपम् यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिः असुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणश्चक्तिः ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषण कौमारी शक्तिहस्ता च मयूरवरवाघन योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिः गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलम् रूपम् या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीम् बिभ्रती तनु नारसिंही नृसिंहस्य बिभ्रती सदृशम् वपुः प्राप्ता तत्र सताक्षे प्रक्षिप्त नक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिः ईशानो देवशक्तिभिः अन्यन्तामसुराः शीघ्रम् मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात्तु विनिष्क्रान्तादिभीषणा चण्डिकाशक्तिरत्युग्रा शिवा शतनिनादिनी सा च हधूम्रजटिलम् ईशानमपराजिता दूतत्वम् गच्छ भगवन् पार्श्वम् शुम्भनिशुम्भयोः ब्रूहि शुम्भौ निशुम्भम् च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभताम् देवा सन्तु हविर्भुजः यूयम् प्रजातपातालम् यदि जीवितुमिच्छथ पलावलयपादध चेत् भवन्तो युद्धकाङ्क्षिणः
तदागच्छत तृप्यन्तु मच्छिवाः पिशितेन वः यतो नियुक्तो दैत्येन तजा देव्या शिवस्वयं शिवदूतीति लोकेऽस्तु ततः साक्षादिमागता तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातम् महासुराः अमर्षा पूरिता जग्मुः यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरसिक्तिष्टिवृष्टिभिः ववर्षुरुद्धता वर्षास्ता देवीमवरारयः सा च तान् प्रहितान् बाणान् शूलशक्ति परश्वत्थान् चिच्छेदलीलयाध्याता धनुर्मुक्तैर्मघेषुभिः तस्याग्रतस्तथा काली शूलपादविदारितान् खट्पाङ्गपोथितामुश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेपः तवीर्याङ्गतौजसः ब्रह्माणी चाकरोच्छत्रून् येन येन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघानकौमारी तथा शक्त्यातिकोपन ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासीरसुराः शिवदूत्यभिदूषिताः हेतुः पृथिव्याम् पतितांस्तांश्च खादाधसा तदा इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवा हरिसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणः अर्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्याम् तत्प्रमाणस्तदासुरः युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रीस्तवज्रेण रक्तबीजमताडयतु तुलिशेना तस्याशुः तमुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवाः समम् मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा भवाः रक्तम् पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनौ चक्रेणाभिजघानः गदया ताडयामास ऐन्द्री तमसुरेश्वरम् वैष्णवी चक्रभिन्नश्च रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्प्रमाणैः महासुरैः शक्त्या जघानकौमारी पाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् स चापि गदया दैत्यः सर्वा एवाहनपृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेनासञ्छतशोऽसुराः तैश्चासुरास्तृक्सम्भूतैः असुरैः सकलम् जगत् व्याप्तमासीत्ततो देवा भयमा जग्गुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राहसत्वरा उवाच कालीम् चामुण्डे विस्तीर्णम् वदनम् कुरु मच्छस्त्रपादसम्भूता रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वम् रक्तेनानेन वेगिना भक्षयन्ती चररणे तदुत्पन्नान् महासुरान् एष मेष क्षयम् दैत्यः
क्षीणरक्तो गमिष्यति भक्ष्यमाणास्तया चोग्रानजोत्पत्स्यन्ति जापरे इत्युक्त्वा तां ततो देवी सुरेणाभि जघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वा जघानाथ कदया तत्र चण्डिकाम् न चाश्चावेदनहं चक्रे गदा पातोऽल्पिकामपि तस्याः तस्य देहात्तु बहु शुश्राव शोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्या रक्तपातान् महासुराः तांश्च खादाथ चामुण्डा पपौ तस्य दशोणितम् देवी शूरेण वज्रेण वाणीरशिभिर्वृष्टिभिः जघानरक्तबीजं तं चामुण्डापि दशोणितम् सपपातमही पृष्टे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमधुरमवापुस्त्रिदशानृप येषाम् मातृगणो जातो नरत्तासन्मदोद्धतः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये रक्तबीजवधो नामाष्टमोऽध्यायः।